सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य द्वितीयः श्लोकः। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैर्नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम्। पदच्छेदः सः अयं चतुर्युगसहस्रमितानि अहानि तावन्मिताः च रजनीः बहुशः निनाय निद्राति असौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयम् आहुः अतः अस्य रात्रिम्। अन्वयः। सः अयं चतुर्युगसहस्रमितानि अहानि तावन्मिताः रजनीः च बहुशः निनाय असौ स्वसृष्टैः समं त्वयि निलीय निद्राति अतः नैमित्तिकप्रलयम् अस्य रात्रिम् आहुः। अस्माद् श्लोकादारभ्य चतुर्थश्लोकपर्यन्तं वसन्ततिलकावृत्तं भवति। सः अयं पूर्वोक्तः अयं ब्रह्मा चतुर्युगसहस्रमितानि अहानि तावन्मिताः रजनीः च बहुशः निनाय। चतुर्युगसहस्रमितानि अहानि चतुर्णां युगानां समाहारः। तेषां सहस्रं तेन मितानि। चत्वारि युगानि कानि? कृत त्रेता द्वापर कलि युगानि। कृत त्रेता द्वापर कलि संज्ञितानां चतुर्णां युगानां सहस्रेण मितानि परिमितानि अहानि। चतुर्णां युगानां सहस्रसङ्ख्यया परिमितानि परिच्छिन्नानि। चतुर्युग सहस्राणि ब्रह्मणः दिनम् उच्यते। रात्रिरपि समाना अस्ति। चतुर्युगसहस्रमितानि अहानि कल्पाख्यान् दिवसान् ब्रह्मणः दिनं कल्पः इति उच्यते। चतुर्युगसहस्रमितानि कल्पाख्यानि दिनानि। अहन् शब्दः नपुंसके द्वितीया बहुवचने अत्र अहानि अहः अहनी अहानि। तावन्मिताः रजनीः च तत्समप्रमाणाः रात्रीश्च अर्थात् चतुर्युगसहस्रमिताः एव रजनीश्च बहुशः निनाय। रजनी रात्रिः विभावरी तमस्मिन्यो रजनी यामिनी तमी इति अमरकोशे नामानि सन्ति। रजनीश्च चकारः समुच्चये बहुशः बहुवारं निनाय नीतवान्। सः अयं ब्रह्मा नीतवान्। नीञ्प्रापणे इत्यस्मात् कर्तरि लिट्लकारे परस्मैपदे प्रथमपुरुषैकवचनं रूपं निनाय निन्यतुः निन्युः इति रूपाणि। ब्रह्मणः अनेकानि दिनानि रात्रयश्च एवम् अभवन् इत्यर्थः। रात्रौ किं भवति इति चेत् ब्रह्मा स्वसृष्टैः चराचरैः सह भगवति विष्णौ लयं प्राप्नोति। असौ स्वसृष्टैः समं त्वयि निलीय निद्राति। असौ ब्रह्मा स्वसृष्टैः स्वेन सृष्टैः चराचरैः समम् आत्मना सृष्टैः चराचरात्मकैः पदार्थसार्थैः समं सह समं त्वयि भगवति विष्णौ श्रीनारायणे निलीय विलयं प्राप्य निद्राति स्वपिति। नीपूर्वकात् द्रा उत्सायां गतौ इत्यस्मात् लट्लकारे परस्मैपदे प्रथमपुरुषे एकवचनं रूपम्। असौ ब्रह्मा स्वसृष्टैः चराचरैः समं त्वयि श्रीमन्नारायणे निलीय निद्रातीति।
अयमेव प्रलयः, नैमित्तिकप्रलयः। अतः नैमित्तिकप्रलयम् अस्य रात्रिम् आहुः। अतः ब्रह्मणः निद्रावशात् जातत्वेन नैमित्तिकप्रलयम्, नैमित्तिकं प्रलयं निमित्तजन्यत्वात्, निद्रा निमित्तजन्यत्वात् नैमित्तिकं प्रलयम् अस्य कस्य ब्रह्मणः रात्रिम् आहुः, रात्रिं वदन्ति, आहुः। ब्रूनिव्यक्तायां वाचि लट्लकारे प्रथमपुरुषबहुवचनं रूपम् आह, आहतुः, आहुः। के आहुः? शास्त्रविदः अथवा पुराणविदः, विद्वांसः आहुः। अहः क्षये दिनान्ते ब्रह्मा स्वसृष्टं चराचरं सङ्गृह्णन् एकार्णवे अहीन्द्रतल्पम् अधिशयानेन श्रीनारायणेन सह एकीभूय निद्रां गच्छति। अतः प्रलयस्य ब्रह्मणः स्वापनिमित्तत्वात्, निद्रानिमित्तत्वात् अस्य रात्रिं नैमित्तिकप्रलयम् आहुः। पुराणविदः ब्रह्मदेवस्य रात्रिं नैमित्तिकप्रलयं वदन्ति। सः ब्रह्मा कृतत्रेताद्वापरकलीनां चतुर्णां युगानां सहस्रेण परिमितानि अहानि तथा चतुर्युगसहस्रपरिमिताः रात्रिश्च बहुवारं नीतवान्। असौ स्वसृष्टेः समं भगवति विष्णौ निलीय स्वपिति। अतः पुराणविदः निमित्तजन्यत्वात् नैमित्तिकं प्रलयं ब्रह्मणः रात्रिं वदन्ति। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैर्नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।